श्रीमन्नारायणीयं 10வது दशकं मोक्षाब्धिरागं वैकुण्ठवर्तितबलोदभवत्प्रसादातम्बोजयोनिरसृजत् किल जीवदेहान् स्तास्नूनि भूरुहमयानि ददादिरश्चां जातिर्मनुष्यनिवगानपि देवभेदान् मिथ्यागृहास्मि मदिरागविकोपभीतिर् अज्ञानवृद्धिमिति पञ्चविधां ससृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने द्वदीयचरणं स्मरणं विशुद्ध्यै तावत् ससज्ज मनसा सनकं सनन्दं भूयः सनातनमुनिञ्च सनत्कुमारं ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वद्पादभक्तिरसिका जगृगुर्नवाणीं तावत् प्रकोपमुदितं प्रतिरुन्ददोऽस्य ब्रूमध्यदो जनिमृडो भवदेकदेशः नामानि मे गुरुपदानि चहाविरिञ्चेत् आदौ रुरोध किल तेन सरुद्रनामा एकादशाह्वयदया च विभिन्नरूपं रुद्रं विदाय दयिता वनिताश्च दत्त्वा दावन्द्यदत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाव्रजयनाय च सादरं तं रुद्राभिसृष्टभयदा कृतिरुत्रसङ्ग सम्पूर्यमाणभुवनत्रयभीतचेताः मामा प्रजासृजतपश्चरमङ्गलायेत् याचष्टदं कमलभूर्भवदीरिदात्मा तस्यादसर्गरसिकस्य मरीचिरद्रीस् तत्राङ्गिराग्रदुमुनि पुलः पुलस्त्यः अङ्गादजायद भृगुश्च वसिष्ठदक्षो श्रीनारदश्च भगवान् भवदङ्कृदासः धर्मादिगानभिसृजन्नतकर्दमञ्च वाणीं विदाय विधिरङ्गजसङ्कुलोऽभूत् द्वद्बोधितैः सनकदक्षमुखैस्तनूजैर् उद्बोधितश्च विररामदमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजाननगणात् चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन्नुपायमददेकमजो विभज्य स्त्रीपुंसभावमभजन्मनुदत्वदूभ्यां दाप्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरादिवरुन्दिरोगान् श्रीहरये नमः।